देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्नुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करेषणीम् ईश्वरीं सर्वभूतानां तामिहोपव्ययस्यम् मनसा काममाकोतिं वाचा सत्यमसीमहे पशूनां रूपमन्यस्य वै श्रीशयनाव्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः श्रिदन्तु सिन्धानि चिक्लीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः काम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषाणां यस्तु चिप्रयतो भूत्वा जुहुयादाज्यमन्महं सूक्तं पञ्चदशर्चं च श्रीकामं ॐ श्रीश्चते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्याप्तं कृष्णन्निहाणामम्म इगाण सर्वलोकम्म इगाण पावकानः सरस्वती वाजे ब्रह्माजिनीवती द्विजयं वष्टोदया वासुः पूर्वस्मः सरस्वत्यै नमः महाभिषेकं समर्पयामि शुद्धोदकस्नानं शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्ण्यानामा अवलिप्तारौद्रा नभो रूपाः पार्जन्याः भगवती सरस्वत्यै नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि वस्त्रोपवस्त्रं त्यहाँ वस्त्रमा यसो स्पर्श गरिदिनुहोस् वस्त्र छैन नि बोली चढाइदिनु बोली वस्त्रोपवस्त्रं शीतवा ओम सुजातो ज्योतिघासः सर्वपरुथमा सदस्वः वासो अग्नेश्वरूपगुं संव्यस्वपिवावसो शीतवातोष्णसन्त्राणं लज्जाया रक्षणं फलं देहालङ्करणं वस्त्रम् अतः शान्तिं प्रयच्छ मे वस्त्रोपवस्त्रं समर्पयामि वस्त्रोपवस्त्रान्ते आचमनीयं जलं समर्पयामि दुरादर्शां नित्यपुष्टाङ्करेषणे ईश्वरीं सर्वभूतानां तामिहोपव्यये श्रियं चन्दनं समर्पयामि कुङ्कुमं समर्पयामि अक्षताः अक्षराबिन्दौ अक्षन्नमी मदन्तस्वप्रिया अलोकता स्तोत्रस्ववानो विभ्राणमुष्टया मुनिजो जान्विन्दते हरि अक्षतान् समर्पयामि पुष्पं पुष्पमाला वो माला है जो है ओखदेः प्रतिमोदुद्भं पुष्पवतेः प्रसूवरेः अस्वा इव सचित्वरेर्वेरुदः पारश्वः ॐ माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजातप्रतिगीयताम् शीतमाला चढाइदिनुहोस् पुष्पं पुष्पमालाञ्च समर्पयामि देउन सबैका हातमा एक एउटा पुष्प देऊ पुष्पम चढाइदिनुहोस् अब श्रृंगार आदि जे छ त्यो पनि चढाइदिनुहोस् ओम अहिरिव भोगैः पर्जेति बाहुञ्ज्याया हेतिं परिबाधमानः हस्तग्नो विश्वात् वायुना निविद्वान् पुमान् पुमात् सम्परिपात विश्वतः
नीतिं परिवादमानः दमानः हस्तगनो विश्वात् वायुना निविद्वान् पुमान् पुमान् संपरिपातु विश्वातः